गंधलिपं तदक्षलोकसुराधनं दिवं महानुभावं पुरुषोत्तमोत्तमं सान्द्राम्बुदापं श्रीशङ्खवासनं प्रसन्नवक्त्रं रुचिरायलेक्षणं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द वैकुण्ठदर्शनं भगवान् कालीकुण्डर अर्जुनुడు तदक्षलोकसुराधनं दिवं महानुभावं पुरुषोत्तमोत्तमं सान्द्राम्बुदापं श्रीशङ्खवासनं प्रसन्नवक्त्रं रुचिराजलेक्षणं महामणिव्रातकिरीटकुण्डल अवापरिक्षिप्तसहस्रकुण्डलं प्रलम्बचारुपष्टभुजं समौस्तुभं श्रीवत्सलक्ष्मं वनमालयावृतं सुनन्दनन्दप्रमुखैः स्वभाषणैः चक्रादिर्मूर्तिधरेर्निजायुधैः पुष्ट्यास्त्रिया कीर्त्यजयाखिलग्निभिः विशेष्यमानं परमेष्टिनां बलिं भवन्त आत्मानमनन्दमच्युतः विष्णुश्च तद्दर्शनदातसात्वतः तावादौवाहभूमा परमेष्टिनां प्रभुः श्रद्धाञ्जलिस्तत्सिलमुग्धया गिरा निजात्मजामेन्वयोर्निरुक्षुणा अयोपनीता मुनिधर्ममुक्तये कलापतीर्णौ अमरेर्भाणुरभासुरान् अत्रेकपूजस्मरयेदं अन्तिमे निजात्मजामे युवयोर्निरुक्षुणा अयोपनीता मुनिधर्ममुक्तये कलापतीर्णौ अमरेर्भासुरान् अत्रेकपूजस्मरयेदमन्तिमे पूर्णकामोऽपिवां करनारायणो ऋषिः धर्मम् आचरतां स्थित्यै हृदवो लोकसङ्ग्रहम् इत्यादिष्टो भगवदातो कृष्णौ परमेष्टिना ॐ इत्यादिभूमानम् आदाय द्विजधारकान् निवर्ततां सहस्रं धाम सम्प्रकृष्टौ यथागतं विप्राय दद्युः पुत्रान् यथा रूपं यथा भयः ईशाम्न वैष्णवं धाम पार्थपरमनिश्चितः यत्किञ्चिदे पौरुषं पुंसां मेने कृष्णानुगम्बितम् ईशाम्न वैष्णवं धाम पार्थपरमनिश्चितः यत्किञ्चित् पौरुषं पुंसां मेने कृष्णानुगम्बितम् ईदृश्यान्यनेकानि ईशानि यत्प्रदर्शयन्ते पूजे विषयान् ग्राम्यान् ईशे चात्यूर्जिनैर्मगैः भगवर्षाखिलान् कामान् प्रजासु ब्राह्मणादिषु यथा कालं यदैवेन्द्रः भगवान् सैष्ठमास्थितः भगवर्षाखिलान् कामान् प्रजासु ब्राह्मणादिषु यथा कालं यदैवेन्द्रः भगवान् सैष्ठमास्थितः अत्वा निर्वाणधर्मिष्ठान् घातयित्वार्जुनादिभिः अञ्जदावर्तयामास धर्मं धर्मसुधादिभिः अत्वा निर्वाणधर्मिष्ठान् घातयित्वार्जुनादिभिः अञ्जदावर्तयामास धर्मं धर्मसुधादिभिः भवदेमाभ्रागे पावंस्यां दुर्गिलायां नमस्कन्देवतराब्धे निजकुमार आनयनं नाम एकोननवतिनमध्यायः। ॐ नमो भगवते वासुदेवाय।